हरिः ओम। आगृह्णेन रजसा वर्धमानो निवेशयन्नमृतं मर्द्यञ्च हिरण्य एन सवितारथेन देवो जाति भुवनानि पश्यन्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि। त्वां गन्धर्वा अखडौ स्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्यक्ष्मादमुच्यत अक्षन्नमी मदन्तैजवप्रिया अदूघद हस्तोघद स्वभानवो बिभ्रानविष्ठयामती जोजान् विन्द्रते हरि। चन्दनं समर्पयामि। चन्दनस्योपरि अक्षदां समर्पयामि। अहिरिव भोगैः वर्जेति बाहुञ्जाया हेतिं परिबाधमानः हस्तग्नो विश्वावयोनान् विद्वान् पुमान् पुमाग्गुसं परिपातु विश्वदाः। हरिद्रादि सकल सौभाग्यमाङ्गलिकद्रव्याणि समर्पयामि। ऋतुकालोद्भव पुष्पाणि समर्पयामि। ओषधीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अश्वा इव सजिद्वरीर्विरुधः पारैष्ण्वः सुमाल्यानि सुगन्धिनि मालत्यादिनि वै प्रभो मया नीतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। ऋतुकालोद्भव पुष्पाणि समर्पयामि। सायंकाले नैवेद्यः।